चरित्रस्य प्रथमचरित्रस्य ब्रह्मादि महाकाली देवता गायत्री चन्दनन्दासतिरक्षदन्ति कविजनग्निस्तत्त्वनिर्विभेदस्वरूपं श्रीमहाकालीश्वरूपाभिमलादेवी प्रीत्यरथे प्रथमचरित्ररथे विनियोग वं खड्गं चक्रगदेषु चापपरिघानसुलम्बुशून्ये शिरः शङ्खं संदधतिमिकरैस्त्रिनयनां सर्वाङ्गभूषावृतां यदास्मदिदेवस्य पाददशकान् सेवे महाकालिकन्नजामस्तौत्सपिते हरौ कमलजो हन्तुं मधुं कैटभं महाकालीस्वरूपायै ह्रीङ्गिमूलायै ध्यानपुष्पं समर्पयामि नमस्कार करोमि नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृत्यै भद्रायै निरतः कटकास्मराय ॐ नमस्तण्डिकायै ओम ऐं मार्कण्डेय उवाच ओम सावर्ण्ये सूर्यतनयो जो मनो कथ्यते स्तमो निशामुयत्तदपत्तिं विस्तरकरतो मम महामायानुभावेन तथा मन्नं पराधिपो सर्वभूव महाभाग सावर्ण्ये स्तनयो रवेः स्वारुचि सन्दरे पूर्वं चक्रवं ससमद्भवः सुरथो नमरागा भूत समस्ते गिरिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्राणि भूरसान् बहुभुः सत्रबहुपाः कुलाभिध्वंसिनस्तदा तस्य तैरवद्युद्धमति प्रबलधन्यनाहनीनैरपि सदैर्युद्धे पराविध्वंसिभिजितः ततः स्वपुरमाया त्वनिजदेशाधीपो भवताक्रान्तः स महाभाग स्तैस्तदा प्रबलानिभिरमाच्यैर्वैभिः दुष्टैर्दुर्बलस्य दुरात्मभिः कोशो बलं चापभूतं तत्रापि स्वपुरे ततः ततो मृगयाभ्याजेन हृतसाम्यः स भूपतेः एकाकी हयमारुह्य जगामघनं वनं सतत्राश्रममुद्राख्यबीजपर्यस्य मेधसः प्रशान्तसपराख्यं मुनिशिष्यपशोभितं तस्योकञ्चित् सकालं च मुनिनाथेन सत्कृतः एकस्य तच्च विचरं तस्मिन् मुनिवराश्रमे स्वचिन्तयतदा तत्र ममकाकुष्ठचेतनः मत्कृपैः पालितं पूर्वं हीनं गुरं हि तत्मद्भृत्यैः स्वैरसद्वृत्तैः धर्मतः बाल्यतेन वामधर्मेषु प्रधानमेषुरः स्वधामतः मुम्बैरिवसञ्जातः काम्भोकानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवं त्यज्य ध्रुवञ्चन्यमहीभृतां सम्यक् द्वेषैस्तैः दुर्पदिभिः सततं वेयनिसञ्चितः सुनिदुःखेन क्षयं कोशो गमिष्यति यतच्छन्यत सततं चिन्तयमास पार्थिवः तत्र विप्रसमाभ्यासे वैश्यमेकं ददर्शतः चतुष्टस्तनकस्थं हेतुष्टकमनेत्रकः सशोकैव कस्मात् त्वं दुर्मनैव लक्ष्यसे विद्याकन्यवतस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच सतं वैश्यः रसयावृतोल्लुपं वैश्य उवाच समाधिर्नाम वैश्योः वोत्पन्नोध्वनिनाम्बरे पुत्रदारैर्निरस्तश्च धनलोभाप्रसादविभीनस्तधनिर्धारै पुत्रैरामय मे धनं वनमभ्यागतो दुःखी निरस्तस्साप्तबन्धुभिः न वेत्मि पुत्राणाम् कुशलात्मिकानि प्रवृत्तिं सुजनानां तदारणं ततः संस्थितः किन्नु तेषां विवेक्ष्ये मम क्षमं किन्नु सन्ततं पठन्ते किन्नु संवृत्ता दुर्वृत्ताः किन्नु मे सुताः राघवाच दैन्द्रस्तो भवालुब्धै पुत्रदान अधिविधनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसम् वैश्यवात्रैवमेतदशा प्राह भवानस्मदसन्नताः किं करोमि न बध्नाति मम निष्ठुरतां मनः जैः सन्तर्यपि कृष्णेऽहं धनलुब्धे निरकृताः पतेषु धनहार्दन्तः दिग्गस्य वै मनः किमित्तं न भिजानामि जानन्नपि महामते जातिं प्रवणं चित्तं विगुणेश्व विबन्धुषु तेषां कृते मे निःश्वासो धर्मनश्चं तदायते करोमि किं जन्मनस्ते स्वप्रीतिषु निष्ठुरं मार्कण्डेय उवाच ततस्तव सहितो विप्र तं मुनिं समुपस्थितौ समाधिनमो वैश्वसुरसपतिवसन्तमाहं गतात् दुर्धन्यायं तदर्हम् जनसंवेत्तुं भविष्टु कथः काश्चिच्चक्रतो वैश्यपार्थिवो राजोवाच भगवन् तामहं द्रष्टुमिच्छाम्येकं वदस्वत दुःखाय जन्यमनसः सुचेताय तदङ्गे नाम मत्वं गतराज्यस्य राज्यङ्गेषु क्लेशपि जानत्वपि तथाज्ञ शक्तिमेतरमुनिषत्तमयं च निकृतः पुत्रैदानैः भृत्यैस्तबन्धितः स्वदनेन तसञ्चक्तः ते दुहार्ति तथाकृते भूमि सततमहं च ताविपत्यन्तदोषितो दुष्टदोषेऽपि मम कुष्ठमानसोदत्तिमेतन् महाभाग जन्मो ज्ञानिनोरपि ममास्य च भवते सविवेकामस्य पुरतारुषिदुवाच ज्ञानमत्ति समस्तस्य यन्तर्विषयगोचरे विषय च महाभाग
जाति चैवं पृथक् पृथक् निबन्धः प्राणिनां केते जातावन्धः तथा परे गच्छति वा तथा रात्रौ प्राणिनां तुल्यदृष्टयो ज्ञानिनो मनुजाः सत्यं किन्तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षी मृगादयो ज्ञानं तत्तन्मनुष्याणां दत्ते साङ्गपक्षिणां मनुष्याणां तदत्ते सन्तुल्यमन्य तथो भयोः ज्ञानज्ञ सत्यपश्येतान् स्वतममितावतन्तु शोकणमुख्याकृतान् हतपिड्यमानान् भिक्षुधामनोषामनुजव्याघ्रसभिलासासुतान् ततेलुभात् तत्युपकाराय नन्यतानि किन्न पश्यसि तथापि ममता वर्ते भगवते निपातिता महामाया प्रभावेण संसारस्थितिकारिणा तन्नाथ विस्मयकार्जुजुगनिद्रागतपते महामाया हरिश्वैषा तया समूह्यते जगतज्ञानी नाम पितृतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रदक्षति तया विसृज्यते विश्वम् जगदेत चराचरं स्वैषा प्रसन्ना वरुदा नृणान्यं भवति मुक्तये सा विद्या परमा मुक्ते हेतुभूता सनातनी संसारपदये पुष्टसैव सर्वेश्वरेश्वरी राजोवाच भगवन् कायी सा देवी महामायेति जाम्भवान् प्रवीति कथमुत्पन्ना सा कर्मास्या सकलनिजः तत्प्रभावतः सा देवी जत्स्वरूपा तद्भवा तत्सर्वं स्वतुमिच्छामि ततो ब्रह्मविदाङ्गर ऋषिजुवाच नित्यैव सदगणमूर्ते स्वया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थ भागीर्भवति सा तदा उत्पन्नेति तदा लोके सा नित्यमभिधीयते योगनिद्रां तदा विष्णुतवर्ते कर्णविकृते आश्चर्यसे समभवत् कल्पान्ते भगवान् प्रभूतराद्दावसुरो घोरो विख्यातो मधुकैटभो विष्णुकर्णमरुदभूतौ हन्तुं ब्रह्माण्डमुद्यतौ स्वनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तपस्रो चोग्रो प्रसुप्तं तदनार्दनं तुष्टावचोगनिद्रान्तामेकाग्रहृदय स्थितः विबोधनार्थाय हरिनेत्रकृतालयं विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवती विष्णोरतुलां स प्रभु ब्रह्मोवाच त्वं स्वहा त्वं स्वधा त्वं हि वसटकार सुरात्मिका सुधात्मचरणे तेत्पितामात्मात्मिकाचितामद्धमात्माचितानित्यादानुचार्याविशेषतत्वमेव संज्ञासादिचित्वं देवी जननी परात्वरे तद्धार्यते विश्वमे त्वयेतत्सृज्यते जगत्त्वयेतत्पल्यते देवी तमस्सन्ते च सर्वदा विसृष्टौ सृष्टिरूपात्वं स्थितिरूपार्थपालने तथा संहृतिरूपान्ते जगत्तोऽशजगन्मये महाविद्या महामाया महामेधा महाश्रुतिः महामुहात् भवती महादेवी महासुरी प्रकृतिः त्वं हि सर्वस्य गुणत्रयविभाविनी कालरात्रिर्महारात्रि मोहरात्रि तदारुणा त्वं सिद्धमेश्वरी त्वं गिरि त्वं बुद्धिर्बोधलक्षणा बुद्धितदागोष्ठित्वं सन्ति चन्दिरेव च कठिनी शूलिनी घोरागदिनी चक्रिणी तथा संखिनी चापिनी बाणमुसुण्डी परिधाविधा सौम्या सौम्यतराशेषा सौम्येभ्यस्पति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी दत्त किञ्चित् भजति वस्तु षोडशतवाक्यात्मके तस्य सर्वस्य या शक्तिः सा त्वं किं स्तूयसे तदा दया त्वया जगत्सृष्टाद्गतपाद्गतिजो जगत् सोऽपि निद्रावसन्नितः अस्त्वां स्तोतुमिहेश्वरः विष्णोः शरीरग्रहणमहं सामयेव च कलिता चेतस्तोस्तां स्तोतुं शक्तिमान् भवेत् सा त्वं विघ्नप्रभावैश्वै गुरुदानैर्देव संस्कृता मोहयेतु दुराभर्षावसुरो मधुकैटभो प्रबोधं च जगत्स्वामिनियतामच्युतो लघु बोधश्च क्रियतामस्य हन्तु मे तु महासुरो ऋषिरुवाच एवं सुता तदा देवी तामसी तत्र वेधसा विष्णुः प्रबोधनार्थाय निहन्तु मधुकैटभो नेत्रास्य नसिकाबाहुहृदयेभ्यस्ततो रसः निर्गम्य दर्शने तस्थो ब्रह्मणोऽभ्यक्तजन्मनः तस्थौ च जगन्नाथस्तया मुक्तजनार्दनः एकात्मदेहि शरणात्मतः च ददृशे ततो मधुकैटभौ दुरात्मानामतिविर्य पराक्रमौ क्रोधरक्तिखनावक्तुं ब्रह्माणञ्जनितोद्यमौ समुत्थाय ततस्ताभ्यां युजुरे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुग्रहणो विभोः तावत्ते वर्णमत्तो महामाया विमोहितौ उक्तवन्तो परस्मृतप्रियतामिति केशरण्ये श्रीभगवान् उवाच भवेतामुद्यमे तुष्टो मम बध्याबुभावपि किमन्येन वर्णात्र एतावद्धीवृतं मम ऋषिर्वाच वञ्चिताभ्यां चितदात् सर्वमापोमयं जगत् विलोक्यताभ्यां वदितो भगवान् कमलेक्षण अवाङ्गहि न दत्तर्भिशलीलेन परिहृता ऋषिरुवाच तथेत्युक्ता भगवता शङ्खचक्रगदाभूता कृत्वा चक्रणवैच्छिन्नेन गणे शिरसेतयो एवमेषा समुत्पन्ना ब्रह्मणा संस्कृता स्वयं प्रभाववस्या देव्यास्तु भूयः शृणु वदामि ते ॐ तत्सत् ॐ तत्सत् ॐ तत्सत् जय जय श्रीमार्कण्डेयपुराणे साबरमणि के मन्वन्तरे देवी महात्म्ये प्रथम